सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ अष्टादशोऽध्यायः। सूत उवाच यो वै द्रौण्यस्त्र विप्लुष्टो न मातुरुदरे मृतः अनुग्रहाद् भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपो उत्थिताध्यस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोर्भयाद् भगवद्यर्पिताशयः उत्सृज्य सर्वतः संघं विज्ञाताजितसंस्थितिः वैयासकेर्जहो शिष्यो गंगायां स्वं कलेवरं नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमो अन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावधीशो महान् उर्व्याम् आभिमन्यव एकराट् यस्मिन्नहनियर्ह्येव भगवान् उत्ससर्जगाम् तदैवेहानुवृद्धोऽसौ अधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् किं नु भालेषु शूरेण कलिना धीरभीरुना अप्रमत्तः प्रमत्तेषु यो वृको नृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कतोपेतम् आज्ञानं यदपृच्छथ या याः कथा भगवतः कथनीयोर्कर्मणः गुणकर्माश्रयाः पुंभिः संसेव्यास्ता बुभूषुभिः ऋषय ऊचुः सूत जीव समाः सौम्य शाश्वतीर्विशधं यशः यस्त्वं शंससि कृष्णस्य मर्त्यानाम् अमृतं हि नः कर्माण्यस्मिन्ननाश्वासे धूमधूम्रात्मनां भवान् आपाययति गोविन्द पादपद्मासवं मधु तुलयामलवेनापि न स्वर्गं न अपुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः को नाम तृप्येद्रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वराये भवपाद्ममुख्याः तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् स वै महाभागवतः परीक्षित् येनापवर्गाख्यमधप्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन बीजी खगेन्द्रध्वजपादमूलम् तन्नः परं पुण्यमसंवृतार्थम् आख्यानमध्यद्भुतयोगनिष्ठम् आख्याहि अनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामम्। सूत उवाच अहो वयं जन्मभृतोऽध्यः स्म वृद्धानुवृत्त्यापि विलोमजाताः दौष्कुल्यमाधिं विदुनोति शीघ्रं महत्तमानामभिधानयोगः कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य यो अनन्तशक्तिर्भगवान् अनन्तो महद्गुणद्वाद्यमनन्तमाहुः ये तावतालं ननु सूचितेन गुणैरसाम्यानतिशायनस्य
इत्वेतरान् प्रार्थ्यतो विभूतिः यस्याङ्घ्रिर्येनुं जुषतेन भीप्सोः अतापि यत्पादनकावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्बः शेषं पुनाद्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुरक्ता सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन्नहिंसोपशमस्वधर्मः अहं हि पृष्टोर्यमणो भवद्भिः आचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मसमं पतत्रिणः तथा समं विष्णुगतिं विपश्चितः एकदा तनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतश्रान्तः क्षुतितस्तृषितो भृशं जलाशयमचक्षानः प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राण मनोबुद्धिं उपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतम् अविक्रियं विप्रकीर्णजडाच्छन्नं रौरवेनाजिनेन च विशुष्यतालुरुदकं तथा भूतमयाचत अलब्धतृणभूम्यादिः असम्प्राप्तार्घ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानाश्चुकोपः अभूतपूर्वसहसा शुद्धृभ्यामर्धितात्मनः ब्राह्मणं प्रत्यभूद्ब्रह्मन् मत्सरो मन्युर्येव च स तु ब्रह्मर्षेरंसे गतासु मुरघं रुषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निभृताशेष कर्णो मीलिते क्षणः मृषा समाधिराहोस्वित् किं नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्बकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीव्नां बलिभुजाम् इव स्वामिन् यगं यद्धासानां द्वारपानां शूनाम् इव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे ध्वास्तः स भाण्डं भोक्तुमर्हति कृष्णे गते भगवती शास्त्र्युत्पतगामिनां तद्भिन्नसेतूनध्याहं शास्मि पश्यत मे फलम् इत्युक्त्वा रोषतां राक्षो वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तक्षकः सप्तमेहनी दंक्ष्यति स्म कुलाङ्गारं चोदितो मे तदद्रुहं ततोऽभ्येत्याश्रमं भालो गले सर्पकळेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोधः स वाङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्री दृष्ट्वा स्वांसी मृतोरघं विसृज्य पुत्रं पप्रच्छ वत्स कस्मादिरोदिषि केन वा ते अपकृतम् इत्युक्तः स न्यवेदयत् निशम्य
मुक्तम् अथ धर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दते अहो भतां वो महदज्ञते कृतम् अल्पीयसि द्रोह उरुर्दमो धृतः न वै नृभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेन गुप्ता विन्धन्ति भद्राण्यकुतो भया प्रजाः अलक्ष्यमाने नरदेव नाम्नि रताङ्गपानावयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्ष्यति अरक्ष्यमाणो विवरूतवत्क्षणात् तदध्यनः पापमुपैत्यनन्वयं यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं घ्नन्ति शपन्ति वृञ्जति पशून् स्त्रियोर्तान् पुरुदस्य वो जनाः तधार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः तथोऽर्थकामाभिनिवेशितात्मनां शूनां कपीनाम् इव वर्णसङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवाः साक्षान्महाभागवतो राजर्षिः हयमेधयाटे क्षुद्रोच्छ्रमयुतो दीनो नैवास्मत् चापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः शप्ताः क्षिप्ताः तापि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यतन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्भनं नाम 18 अध्यायः।